सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कटुवचनं न युक्तं। किं ब्रह्मभोजनवार्तां श्रुत्वा अत्र उपस्थितं? विना श्रमं भोजनस्वीकारः पापाय इति किं भवान् न जानाति? काचित् सेवा क्रियताम्। अत्र वेदज्ञाः उपविष्टाः सन्ति। तेषां निमित्तं चन्दनस्य उद्घर्षणं क्रियताम् इति कञ्चित् युवकं तर्जनस्वरेण आदिष्टवान् मठस्य व्यवस्थापकः। एतम् आदेशं श्रुत्वा स युवकः यद्यपि खिन्नः तथापि प्रतिवचनं किमपि अनुक्त्वा चन्दनकाष्ठखण्डं स्वीकृत्य उद्घर्षणम् आरब्धवान्। उद्घर्षणं कुर्वन् सः रामनामजपम् अकरोत्। किञ्चिदनन्तरम् अज्ञाततया एव तेन अग्निसूक्तपठनम् आरब्धम्। घण्टां यावत् उद्घर्षणं कृतं तेन। तावता पर्याप्ततया चन्दनलेपः सिद्धः आसीत्। अतः कश्चन परिचारकः तत् स्वीकृत्य गतवान्। स युवकः अग्निसूक्तं पठन् एकत्र उपविष्टवान्। वेदज्ञाः मस्तकं शरीरं च चन्दनेन लिप्तवन्तः। अनन्तरक्षणे एव तेषां देहे महान् तापः आरब्धः। तापम् असहमानाः ते नितरां कष्टम् अनुभूतवन्तः। व्यवस्थापकः एतद् दृष्ट्वा प्रवृत्तं किं स्यात् इति ऊहितवान्। चन्दनस्य प्रभावः एव एषः इति निर्णीय सः युवकस्य समीपं गत्वा, मान्यवर, अज्ञानकारणतः मया कटुवचनम् उक्तं। तदर्थं क्षन्तव्यः अहम्। भवान् वेदज्ञानानां तापं निवारयतु कृपया इति प्रार्थितवान्। स्वस्य प्रमादं लक्षितवान् युवकः लज्जया शिरः अवनमय्य वरुणसूक्तम् अपठत्। तस्मात् वेदज्ञाः शीतलताम् अनुभूतवन्तः। ततः ब्रह्मभोजनकार्यक्रमः निर्विघ्नं परिसमाप्तः। एषः एव तरुणः अग्रे आचार्यपीठम् आरूढवान् राघवेन्द्राचार्यः इति ख्यातः अभवत् च।